ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषः शिवतमा शिवं बभूवते धनुः। शिवाचरव्या यातवतया नो रुद्रमृडया। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवासन्तमया गिरिशन्ताभिषाकसीः। यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्घ्रित्रतां कुरु माहिगुंसे पुरुषं जगतो। शिवेन वशसा त्वा गिरिशाच्छा वदामसि। यदा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतु। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक्। अहीगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुणवत बभ्रुस्सु मङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेडयीमहे। असव्यो वसत्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे। अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नयोर्ध्यां। याश्च ते हस्तैषवपराता भगवो वप। अवतत्यदनुस्त्वगुं सहस्राक्षशतेषुधे। निशीर्यशिल्यानां मुखा शिवो नः सुमना भव। विज्यं धनुक्कपर्धिनो विशल्यो बाणवागुम् उत। अनीशन्नस्येषव आभुरस्य निषङ्गतिः। याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुदिस्तवारे अस्मन्निधेहितं। शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो। नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो। नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो। नमो बब्लुसाय विव्याधिनेन्नानां पतये नमो। नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो। नमो भवस्य हेत्यै जगतां पतये नमो। नमो रुद्राय तताविने क्षेत्राणां पतये नमो। नमः सूताय हन्त्याय वनानां पतये नमो। नमो रोहितायस्तपतये वृक्षाणां पतये नमो। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो। नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो। नम उच्छैर्घोषाय क्रन्दयते पत्तीनां पतये नमो। नमः कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो। नमः ककुबाय निषङ्गिने एष्टेनानां पतये नमो। नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो। नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो। नमो निचेरवे परिचरायारण्याणां पतये नमो। नमः सृकाविभ्यो जिगागुं सद्भ्यो मुष्णतां पतये नमो। नमोऽस्ति मध्यो नक्तञ्चरब्जप्रकुन्तानां पतये नमो। नम उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो। नम इषुमद्यो धन्वाविभ्यश्च वो नमो। नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो। नम आयश्चद्यो विषुर्यद्भ्यश्च वो नमो। नमोऽस्यद्यो विद्यद्भ्यश्च वो नमो। नम आसीनेभ्यः शयानेभ्यश्च वो नमो। नमः स्ववद्यो जग्रद्भ्यश्च वो नमो। नमस्तिष्ठद्यो दावद्भ्यश्च वो नमो।
नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहतेभ्यश्च वो नमो नमो गुस्सेभ्यो गुस्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महध्याक्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्यो धन्वकृद्यश्च वो नमो नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीडुष्ठमाय शेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्वने च नमो अग्र्याय च प्रथमाय च नम आसवे शाजिराय च नमः सेग्र्याय च सेभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आसुसेनाय चासुरथाय च नमः सूराय चावबिन्दते च नमो वर्मिने च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्घिने शेषुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाद्याय च वैसन्ताय च नमः कोप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नम ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः स्यङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेध्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शस्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिन्याय च प्रपत्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णसद्ध्याय च नमोपगुरमानाय चाभिघ्नते च नम आखिरते च प्रखिरते च नमो वक्खिरिकेभ्यो देवानागं हृदयेभ्यो नमो
विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहितां येषां पुरुषाणामेषां पशूनां मा भेरोमम् येषां पुरुषाणामेषां पशूनां मा भेर्मा रोमो येषां किञ्चना ममतु या ते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तमसे कबद्धिने क्षयद्वीराय प्रवरामहे मतिं यदा नस्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनूमयस्कृधिक्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराय जे पिता तदस्यामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधीप्यतरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविस्मन्तो नमसा विधेमते आरात्ते गोघ्नवतपूरुषग्ने क्षयद्वीराय सुं नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यदा च नः शर्म यच्चद्विवरः स्तुहि श्रुतं गर्तसदैयुवानं मृगन्न भीममुपहन्तु मुग्रं मृडा चरित्रे रुद्धस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिनो रुद्धस्य हेतुर्वृणक्तु परित्वेषस्य धुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीर्वस्तोकायतनयाय मृडया मीडुष्टमसि वो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रधागहि विकीर्तविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवासिति कण्ठा सर्व अधः क्षमाचराः नीलग्रीवासिति कण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसिकासक्कबद्धिनः ये अन्नेषु व्यध्यन्ति पात्रेषु पिबतो जनानो ये पदां पतिरक्षय ऐलवृधा युव्युतः ये तीर्दानि प्रचरन्ति शुकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याय्येऽन्तरिक्षे ये दिवि येषामन्नं वातो वरुषमिषमस्तेभ्यो दश प्रासेर्दश दक्षिणा दश प्रतीशेर्दशो देशेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं जिस्मो यश्च नो द्वेष्टितं वो जम्भे दधामि त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषुसुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रं नमो ओभिर्देवमसुरन्धुवस्य अयं मे हस्तो भगवानयं मे भगवत्तरः अयं मे विश्वभे एष जोयगुं शिवाभिमर्शनः एते सहस्रमयितुं पाशा मृत्यो मत्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ॐ शान्तिः शान्तिः शान्तिः।